शिवाय सांबाय सगणाय ससोनवे प्रधान पुरुषेशाय हेतवे हेतवे सर्वसिद्धीनां कल्मषक्षय हेतवे भवाब्दिसेतवे तोभ्यन्नमोऽस्तु वृषकेतवे नमस्तुम्बसरस्त्वं विचन्द्रचामरचारवे त्रैलोक्यनकरारम्भमूलस्तम्भाय शम्भवे चित्रियजननाज्जागरोगपदद्वयम् अवियोगरसाभिघ्नमाद्यं मिथुनमाश्रये बिभ्रद्दोर्भ्यस्तपरसखड्गे तद्वामे शैवतोर्भिर्डमरुपतिर्वञ्चुर्वचावङ्गपालौ भीमा हिमाला भरितभुजकटी कर्णमूर्ध्नाजताङ्गः पञ्चास्य श्रेक्षणो साववतुनुतजनान् सर्वदा घोररुद्रः नकुलीशान्तान् योगाचार्य परम्परा द्वादशोत्तरशतान् शिष्यशङ्घान् नमाम्यहम् विराडमरावतारतमहित श्री वृषभेश्वरं भजे उपमन्युतधीजगौतमप्रमुखेभ्योऽपि नमो नमो महद्भ्यः नमस्त्रयश्रेष्ठमहागणेभ्यस्त्रयोदशेभ्योऽपि चतुर्दशेभ्यः गणेश्वरेभ्यो गणनाथकेभ्यो नमो नमः शङ्करकिङ्करेभ्यः महागणेभ्यः रुद्रमन्त्रनुतरुद्रसहस्रकोटिकोटिभ्यदेव मुहुरस्तु नमो नमो महद्भ्यः ॐ स्वगुरवे नमः ॐ परमगुरवे नमः ॐ परापरमगुरवे नमः ॐ संख्यातिप्रमथमहागणेभ्यो देवेभ्यो नमः सर्वेभ्यो महाजनेभ्यो ब्राह्मणेभ्यो नमो नमः अयं मुहूर्तस्सु मुहूर्तो अस्ति भवन्तो महान्तो न गृह्णन्तो अयं मुहूर्तस्सु मुहूर्तो अस्तु श्री महाशंभोराज्ञेय अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भारतवर्षे भरतखण्डे तेरोह दक्षिणदिग्भागे श्रीशैलस्य आग्नेयप्रदेशे आदिवराक्षेत्रे श्री पद्मावती लक्ष्मी समस्त ब्राह्मण हरिहर गुरुचरण सन्निधौ वर्तमान व्यावहारिक चान्द्रमानेन दक्षिणायने श्रावणमासे वासरः अद्य भौमवासरे शुभनक्षत्रे शुभनक्षत्रे शुभयोगे शुभकरण एवं गुणविशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीपरमेश्वरमुद्दिश्य धनिष्ठा नक्षत्रे मकर राशौ जातस्य मंचु मोहन बाबू नामधेयः धर्मपत्नी उत्तराषाढा नक्षत्रे मकर राशौ जातायाः मंचु निर्मला नामधेयवत्याः तालूरु गोत्रोद्भवस्य मंचु विष्णुवर्धन बाबू नामधेयः धर्मपत्नी पूर्वाषाढ़ा नक्षत्रे धनुराशौ जातस्य विष्णुवर्धन बाबू नामधेयस्य यजमानस्य धर्मपत्न्याः रोहिणी नक्षत्रे वृषभराशौ जातायाः मंचु विरानिका नामधेयवत्याः तालूरु गोत्रोद्भवस्य शतभिषा नक्षत्रे कुंभराशौ जातायाः मंचु आर्यान नामधेयवत्याः तालूरु गोत्रोद्भवस्य गोत्रवत्याः शतभिषा नक्षत्रे मंचु विवियाना नामधेयवत्याः तालूरु गोत्रोद्भवस्य आर्द्रा नक्षत्रे मिथुन राशौ तस्य मंचु आवरां भक्त नामधेयस्य तालूरु गोत्रवत्याः अनुराधा नक्षत्रे वृश्चिक राशौ जातायाः मंचु ऐरा विद्या नामधेयवत्याः तालूरु गोत्रोद्भवस्य मखा नक्षत्रे सिंहराशौ जातस्य मंचु मनोज कुमार नामधेयस्य श्रीवत्सस गोत्रोद्भवस्य गोत्रवत्याः आश्लेषा नक्षत्रे कर्काटक राशौ जातायाः मंचु लक्ष्मी प्रसन्न नामधेयवत्याः श्रीवत्सस गोत्रोद्भवस्य मृगशिरा नक्षत्रे वृषभ राशौ जातस्य लक्ष्मीनारायण नामधेयस्य श्रीवत्सस गोत्रवत्याः उत्तराषाढ़ा नक्षत्रे धनुराशौ जातायाः विद्या निर्वाणा नामधेयवत्याः
श्रीवत्सगोत्रोद्भवस्य मृगशिरा नक्षत्रे वृषभराशौ जातस्य श्रीवत्सगोत्रवत्या उत्तराषाढा नक्षत्रे धनुराशौ जातायाः विद्यानिर्वाणानामधेयवत्याः मम सकुटुम्बस्य क्षे दिग्विजयता सिद्ध्यर्थं सर्वशत्रु ऋणरोग इति बाधा निवृत्त्यर्थं मया अनुष्ठिता उद्योग व्यापार व्यवसाय आदि सर्वरंगेषु सर्वतोमुख अभिवृद्ध्यर्थं मम जन्म नक्षत्र नाम नक्षत्र जन्म राशि नाम राशि जन्म लग्न नाम लग्न जन्मांश नामांश वशाच्च ये ग्रहाः अरिष्ट स्थानेषु स्थिताः तैः क्रियमाण करिष्यमाण सूचित भावित आगामी दुष्टारिष्ट परिहार द्वारा आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्धम श्री परमेश्वर प्रीत्यर्थम सद्गुरु साईनाथ संपूर्ण अनुग्रह प्रसाद సిద్ధ్యర్థం మనస్సులో సద్గురు సాయినాథుని స్మరిస్తూ ఉండండి. ఇంకా అనేక విధమైనటువంటి సంకల్పాలని పఠిస్తూ ఉన్నారు. మనస్సులో సాయినాథ స్మరణ చేస్తూ ఉండండి. యజమానస్య జన్మ విస్సహ జన్మ ప్రవృత్యే దక్షిణ పర్యంతం బాల్య యౌవన కౌమార వార్ధక వయో విశేషేషు రహస్య ప్రకాశే చ జ్ఞానాజ్ఞానకృత పాపానాం సర్వేషాం పాపానాం నివృత్త్యర్థం గ్రామే స్థితానాం బ్రహ్మక్షత్ర శూద్రాది చాతుర్వర్ణానాం కాయక వాచక మానసిక త్రైకర్ణికా శేష పాప నివృత్తి ద్వారా బ్రహ్మహత్యాది మహాపాతక నివృత్త్యర్థం జై జై వెంకట